बता शेयर कर Thank you. सकते Thank you so much. Thank you so much, Chandragupta ji, for giving me this opportunity. And good evening, all. Salamo durud be hame dostan. इमरोज मन योग सूत्राए पतंजलि रा के बेजबाने संस्कृत नविश्ते शुदेयस्त बराए शुमा मी खानम. We will be chanting Patanjali Yoga Sutras, which consists of 4 pad, Samadhi pad, Sadhan pad, Vibhuti pad, and Kaivalya pad. So we will be starting with the Patanjali prayer, which is very important, and then we will start the chanting of sutras. So I will be chanting Patanjali prayer first, joining the hands, those who want to join with me, joining the palms in Namaskar Mudra in front of your heart region. Breathe in. योगेन चित्तस्य पदेन वाचाम् मलं शरीरस्य च वैद्यकेन योपाकरोतं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि. Om Shanti Shanti Shanti. Patanjali Yoga Sutrani Ath Samadhi Padaha Ath Yoganuशासनम Yogaschitta Vritti Nirodhaha Tada Drashtu Swarupe Vasthanam वृत्तिसारूप्यमितरत्र वृत्तयः पञ्चतयः क्लिष्टाः प्रमाणविपर्ययविकल्पनिद्रा स्मृतयः प्रत्यक्षानुमानागमाः प्रमाणानि विपर्ययो मिथ्या ज्ञानमतद्रूपप्रतिष्ठम् शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः अभावप्रत्ययालम्बनावृत्तिर्निद्रा अनुभूतविषया सम्प्रमोष स्मृतिः अभ्यासवैराग्याभ्यान्तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकालनैरन्तर्या सत्काराः सेवितो दृढभूमिः दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम् तत्परं पुरुषख्यातेर्गुणवैतृष्ण्यम् वितर्कविचारानन्दास्मिता रूपानुगमात् सम्प्रज्ञातः विराम प्रत्ययाभ्यास पूर्व संस्कारशेषोऽन्यः भव प्रत्ययो विदेह प्रकृतिलयानां श्रद्धा वीर्य स्मृति समाधि प्रज्ञा पूर्वक इतरेषां तीव्र संवेगानामासन्नः मृदुमध्याधिमात्रत्वात् ततोऽपि विशेषः ईश्वर प्रणिधानाद्वा क्लेशकर्म विपाकाशयैरपरामृष्टः पुरुष विशेष ईश्वरः तत्र निरतिशयं सर्वज्ञबीजं स पूर्वेषामपि गुरुः कालेनानवच्छेदात् तस्य वाचकः प्रणवः तज्जपस्तदर्थभावनम् ततः प्रत्यक्चेतनाधिगमोऽप्यन्तरायाभावश्च व्याधिस्त्यान संशय प्रमादालस्याविरति भ्रान्तिदर्शनालब्धभूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेऽन्तरायाः दुःखदोर्मनस्याङ्गमे जयत्व श्वास प्रश्वासा विक्षेप सह भुवः
तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः मैत्री करुणामुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां भावनातश्चित्तप्रसादनम् प्रच्छरदन्विधारणाभ्यां वा प्राणस्य विषयवती वा प्रवृत्तिरुत्पन्ना मनसस्थितिनिबन्धिनी विशोका वा ज्योतिष्मती वीतरागविषयं वा चित्तम् स्वप्ननिद्रा ज्ञानालम्बनं वा यथाभिमतध्यानाद्वा परमाणु परममहत्त्वान्तोऽस्य वशीकारः क्षीणवृत्तेरभिजातस्येव मणेर्ग्रहीतृग्रहणग्राह्येषु तत्स्थतदञ्जनता समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः सङ्कीर्णा सवितर्का समापत्तिः स्मृतिपरिशुद्धौ स्वरूपशून्यवार्थमात्रनिर्भासा निर्वितर्का एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता सूक्ष्मविषयत्वञ्चालिङ्गपरे अवसानम् ता एव सबीजः समाधिः निर्विचारवैशारद्येऽध्यात्मप्रसादः ऋतम्भरा तत्र प्रज्ञा श्रुतानुमानप्रज्ञाभ्यामन्यविषया विशेषार्थत्वात् तज्ज संस्कारोऽन्यसंस्कारप्रतिबन्धी तस्यापि निरोधे सर्वनिरोधा निर्बीजः समाधिः इति पातञ्जलयोगदर्शने समाधिनिर्देशो नाम प्रथमोऽध्यायः। अथ साधनपादः तपस्वाध्यायेश्वरप्रणिधानानि क्रियायोगः समाधिभावनार्थः क्लेशतनुकरणार्थश्च अविद्यास्मिता रागद्वेषाभिनिवेशाः पञ्चक्लेशाः अविद्याक्षेत्रमुत्तरेषां प्रसुप्ततनुविच्छिन्नोदाराणाम् अनित्याशुचिदुःखानात्मसु नित्यशुचिसुखात्म ख्यातिर्विद्या दृग्दर्शनशक्त्योरेकात्मते वास्मिता सुखानुशयी रागः दुःखानुशयी द्वेषः स्वरसवाही विदुषोऽपि तथा रूढोऽभिनिवेशः ते प्रतिप्रसवहेया सूक्ष्माः ध्यानहेयास्तद्वृत्तयः क्लेशमूलकर्माशयो दृष्टादृष्टजन्मवेदनीयः सति मूले तद्विपाको जात्यायुर्भोगाः ते ह्लादपरितापफलापपुण्यापुण्यहेतुत्वात् परिणामतापसंस्कार दुःखैर्गुणवृत्तिविरोधाच्च दुःखमेव सर्वं विवेकिनः हेयं दुःखमनागतम् द्रष्टृदृश्ययो हेयोः हेयहेतुः प्रकाशक्रिया स्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यम् विशेषा विशेषलिङ्गमात्रा लिङ्गानि गुणपर्वाणि दृष्टादृशिमात्रशुद्धोऽपि प्रत्ययानुपश्यः तदर्थ एव दृश्यस्यात्मा कृतार्थं प्रतिनष्टमप्यनष्टं तदन्यसाधारणत्वात् स्वस्वामिशक्त्यो स्वरूपोपलब्धिहेतुसंयोगः तस्य हेतुर्विद्या तदभावात् संयोगाभावो हानन्तदृशे कैवल्यम्
विवेकख्यातिर्विप्लवाहानोपायः तस्य सप्तधा प्रान्तभूमिः प्रज्ञा योगाङ्गानुष्ठानादशुद्धिक्षये ज्ञानदीप्तिराविवेकख्यातेः यमनियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाधयोष्टावङ्गानि अहिंसा सत्यास्तेय ब्रह्मचर्या परिग्रहायमाः जातिदेश काल समयानवच्छिन्ना सार्वभौमा महाव्रतम् शौच संतोष तपस्वाध्यायेश्वर प्रणिधानानि नियमाः वितर्क बाधने प्रतिपक्ष भावनम् वितर्काहिंसा दयाः कृतकारितानुमोदिता लोभ क्रोध मोह पूर्वका मृदु मध्याधिमात्रा दुःखा ज्ञानानंत फला इति प्रतिपक्ष भावनम् अहिंसा प्रतिष्ठायां तत्सन्निधौ वैरत्यागः सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम् अस्तेय प्रतिष्ठायां सर्वरत्नोपस्थानम् ब्रह्मचर्या प्रतिष्ठायां वीर्यलाभः अपरिग्रहस्थैर्ये जन्म कथन्ता संबोधः शौचात् स्वाङ्गजुगुप्सा परैरसंसर्गः सत्त्वशुद्धि सौमनस्य एकाग्र इन्द्रियजयात्मदर्शन योग्यत्वानि च सन्तोषादनुत्तम सुखलाभः कायेन्द्रियसिद्धिरशुद्धिक्षयात् तपसः स्वाध्यायादिष्टदेवता संप्रयोगः समाधिसिद्धिरीश्वर प्रणिधानात् स्थिर सुखमासनम् प्रयत्नशैथिल्यानन्त समापत्तिभ्याम् ततो द्वन्द्वानभिघातः तस्मिन् सति श्वास प्रश्वासयोर्गतिविच्छेदः प्राणायामः स तु बाह्याभ्यन्तरस्तम्भवृत्तिर्देशकालसङ्ख्याभिः परिदृष्टो दीर्घसूक्ष्मः बाह्याभ्यन्तरविषयाक्षेपी चतुर्थः ततः क्षीयते प्रकाशावर्णम् धारणासु च योग्यता मनसः स्वविषया संप्रयोगे चित्तस्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः ततः परमावश्यतेन्द्रियाणाम् इति पातञ्जलयोगदर्शने साधननिर्देशो नाम द्वितीयोऽध्यायः। अथ विभूतिपादः देशबन्धश्चित्तस्य धारणा तत्र प्रत्ययैकतानता ध्यानम् तदेवार्थमात्रनिरभासं स्वरूपशून्यमेव समाधिः त्रयमेकत्र संयमः तज्जयात् प्रज्ञालोकः तस्य भूमिषु विनियोगः तदपि बहिरङ्गन्निर्बीजस्य व्युत्थान निरोध संस्कारयोरभिभव प्रादुर्भावौ निरोध क्षण चित्तान्वयो निरोध परिणामः तस्य प्रशांत वाहिता संस्कारात् सर्वार्थतैकाग्रतयोः क्षयोदयौ चित्तस्य समाधि परिणामः ततः पुनः शान्तोदितौ तुल्यप्रत्ययो चित्तस्य एकाग्रता परिणामः एतेन भूतेन्द्रियेषु धर्मलक्षणावस्था परिणामाः व्याख्याताः शान्तोदिताव्यपदेश्य धर्मानुपाती धर्मी क्रमान्यत्वं परिणामान्यत्वे हेतुः परिणामत्रय संयमादतीतानागतज्ञानम्
शब्दार्थ प्रत्ययानामितरेतराध्यासात् संकरस्तत्प्रविभाग संयमात् सर्वभूतऋतज्ञानम् संस्कार साक्षात्करणात् पूर्वजाति ज्ञानम् प्रत्ययस्य परचित्तज्ञानम् न च तत्सालम्बनन्तस्याविषयीभूतत्वात् कायरूपसंयमात् तद्ग्राह्या शक्तिस्तम्भे चक्षुः प्रकाशा सम्प्रयोगे अन्तर्धानम् एतेन शब्दाद्यन्तर्धानमुक्तम् सोपक्रमन्निरुपक्रमञ्च कर्म तत्संयमात् अपरान्तज्ञानमरिष्टेभ्यो वा मैत्र्यादिषु बलानि बलेषु हस्तिबलादीनि प्रवृत्त्यालोकन्यासात् सूक्ष्मव्यवहितविप्रकृष्टज्ञानम् भुवनज्ञानम् सूर्ये संयमात् चन्द्रे ताराव्यूहज्ञानम् ध्रुवे तद्गतिज्ञानम् नाभिचक्रे कायव्यूहज्ञानम् कण्ठकूपे क्षुत्पिपासा निवृत्तिः कूर्मनाड्यां स्थैर्यम् मूर्धज्योतिषी सिद्धदर्शनम् प्रातिभाद्वा सर्वम् हृदये चित्तसंवित् सत्त्वपुरुषयो संकीर्णयोः प्रत्ययाविशेषो सत्त्वपुरुषयो रत्यन्ता संकीर्णयोः प्रत्ययाविशेषो भोगः परार्थत्वात् स्वार्थसंयमात् पुरुषज्ञानम् ततः प्रातिभः श्रावण वेदना दर्शा स्वादवार्ता जायन्ते ते समाधावुपसर्गा व्युत्थाने सिद्धयः बन्धकारणशैथिल्यात् प्रचारसंवेदनाच्च चित्तस्य परशरीरावेशः उदानजया जलपङ्ककण्टकादिष्वसङ्ग उत्क्रान्तिश्च समानजया ज्वलनम् श्रोत्राकाशयोः सम्बन्धसंयमात् दिव्यम् श्रोत्रम् कायाकाशयोः सम्बन्धसंयमात् लघुतूलसमापत्तेशाकाशगमनम् बहिर्कल्पिता वृत्तिर्महाविदेहा ततः प्रकाशावरणक्षयः स्थूलस्वरूपसूक्ष्मान्वयार्थवत्त्वसंयमाद्भूतजयः ततोऽणिमादिप्रादुर्भावः कायसम्पत्तद्धरमानभिघातश्च रूपलावण्यबलवज्रसंहननत्वानि कायासम्पत् ग्रहणस्वरूपास्मितान्वयार्थवत्त्वसंयमादिन्द्रियजयः ततो मनोजवित्वं विकर्णभावः प्रधानजयश्च सत्त्वपुरुषान्यता ख्यातिमात्रस्य सर्वभावाधिष्ठातृत्वं सर्वज्ञातृत्वं च तद्वैराग्यादपि दोषबीजक्षये कैवल्यम् स्थान्युपनिमन्त्रणे सङ्गस्मयाकरणम् पुनरनिष्टप्रसङ्गात् क्षणतत्क्रमयोः संयमाद्विवेकजम् ज्ञानम् जातिलक्षणदेशैरन्यतानवच्छेदात् तुल्ययोस्ततः प्रतिपत्तिः तारकं सर्वविषयं सर्वथा विषये मक्रमं चेति विवेकजं ज्ञानम् सत्त्वपुरुषयोः शुद्धिसाम्ये कैवल्यम् इति पातञ्जलयोगदर्शने विभूतिनिर्देशो नाम तृतीयोऽध्यायः।
अथ कैवल्यपादः जन्मौषधिमन्त्रतपःसमाधिजा सिद्धयः जात्यन्तरपरिणामः प्रकृत्या पुरात् निमित्तमप्रयोजकं प्रकृतीनां वर्णभेदस्तु ततः क्षेत्रिकवत् निर्माणचित्तान्यस्मिता मात्रात् प्रवृत्तिभेदे प्रयोजकं चित्तमेकमनेकेषां तत्र ध्यानजमनाशयं कर्मा शुक्ला कृष्णं योगिनस्त्रिविधमितरेषां ततस्तद्विपाकानुगुणानामेवाभिव्यक्तिर्वासनानाम् जातिदेशकालव्यवहितानामप्यानन्तरयं स्मृतिसंस्कारयोरेकरूपत्वात् तासामनादित्वं चाशिषो नित्यत्वात् हेतुफलाश्रयालम्बनैः सङ्गृहीतत्वादेशामभावे तदभावः अतीतानागतं स्वरूपतः अस्त्यध्वभेदाधर्माणां ते व्यक्तसूक्ष्मा गुणात्मानः परिणामैकत्वादवस्तुतत्त्वं वस्तु साम्ये चित्तभेदातयोर्विभक्तः पन्थाः न चैकचित्ततन्त्रं वस्तु तदप्रमाणकं तदा किं स्यात् तदुपरागापेक्षित्वात् चित्तस्य वस्तु ज्ञाता ज्ञातं सदा ज्ञाताश्चित्तवृत्तयस्तत्प्रभोः पुरुषस्यापरिणामित्वात् न तत्स्वाभासं दृश्यत्वात् एकसमये चोभयानवधारणम् चित्तान्तरदृश्ये बुद्धिबुद्धेरतिप्रसङ्गस्मृतिसङ्करश्च चितेरप्रतिसङ्क्रमायास्तदाकारापत्तौ स्वबुद्धिसंवेदनम् दृष्टदृश्योपरक्तं चित्तं सर्वार्थम् तदसङ्ख्येयवासनाभिश्चित्रमपि परार्थसंहत्यकारित्वात् विशेषदर्शिन आत्मभावभावना विनिवृत्तिः तदा विवेकनिम्नं कैवल्यप्राग्भारं चित्तम् तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः हानमेषां क्लेशवदुक्तं प्रसङ्ख्यानेऽप्यकुसीदस्य सर्वथा विवेकख्यातेर्धर्ममेघः समाधिः तथा क्लेशकर्मनिवृत्तिः तदा सर्वावरणमलापेतस्य ज्ञानस्यानन्त्याग्नेयमल्पम् ततः कृतार्थानां परिणामाक्रमसमाप्तिर्गुणानां क्षणप्रतियोगी परिणामापरान्तनिर्ग्राह्याक्रमः पुरुषार्थ शून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठा वाचितिशक्तिरिति इति पातञ्जलयोगदर्शने कैवल्यनिर्देशो नाम चतुर्थोऽध्यायः। थैंक यू। बहुत बहुत धन्यवाद मैम, बहुत बहुत धन्यवाद। आपने एक सांस में पूरा का पूरा 195 सूत्र 196 सूत्र को आपने पढ़ दिया। बहुत, ये सच में आप प्रशंसनीय हैं, प्रशंसा की पात्र हैं आप वास्तव में। बहुत। आप थोड़ा पानी पिए मैम, आप थोड़ा पानी पिए, उसके बाद मैं आपसे अनुरोध करूंगा कि आप वो अगर आप पढ़ सकें तो मैम। राइट, ठीक है।